अथ श्री गुरुकृपा कवचम्। गुरुं नमामि सततं सर्वसिद्धिप्रदायकं ज्ञानदं मोक्षदं देवं कृपालुं भक्तवत्सलं। गुरोः कृपावलम्बेन दुःखशोकविनाशनं दुर्लभं लभ्यते ज्ञानं तेन निश्चलमानसं। मन्त्रतन्त्रविदां श्रेष्ठं योगिनां परमं गुरुं भजन्ति ये सतां भावैः तेषां सिद्ध्यन्ति कामनाः। गुरोः चरणयोर्यासां भक्तिर्नित्यं दृढा सदा न तेषां विघ्नदोषाश्च न च क्लेशः कदाचन। कृपादृष्टिः सतां नित्यं गुरोः कृपा मम श्रियः। दारिद्र्यं दुःखसङ्घातं नाशयेत् गुरुभक्तितः। अज्ञानतिमिरं नाशं गुरुर्नेतुप्रकाशकं प्रेमभक्तियुतं चित्तं कुरु मे गुरुदेव मम। रक्षां कुरुष्व मे नित्यं सङ्कटनाशनं प्रभो। सर्वत्र जयमाप्नोति यो भक्त्या त्वां सदा स्मरेत्। गुरोः प्रसादसम्पन्नः भवसागरतारकः संसारदाहविनाशः गुरुः शान्तिप्रदायकः। इदं कवचमिष्टार्थं गुरुं ध्यायन् विचक्षणः यः पठेत् श्रद्धया युक्तः स्याद्वशी सर्वसम्पदाम्। गुरुं नमामि सततं सर्वसिद्धिप्रदायकं ज्ञानदं मोक्षदं देवं कृपालुं भक्तवत्सलं। गुरोः कृपावलम्बेन दुःखशोकविनाशनं दुर्लभं लभ्यते ज्ञानं तेन निश्चलमानसं। मन्त्रतन्त्रविदां श्रेष्ठं योगिनां परमं गुरुं भजन्ति ये सतां भावैः तेषां सिद्ध्यन्ति कामनाः। गुरोः चरणयोर्यासां भक्तिर्नित्यं दृढा सदा न तेषां विघ्नदोषाश्च न च क्लेशः कदाचन। कृपादृष्टिः सतां नित्यं गुरोः कृपा मम श्रियः। दारिद्र्यं दुःखसङ्घातं नाशयेत् गुरुभक्तितः। अज्ञानतिमिरं नाशं गुरुर्नेतुप्रकाशकं प्रेमभक्तियुतं चित्तं कुरु मे गुरुदेव मम। रक्षां कुरुष्व मे नित्यं सङ्कटनाशनं प्रभो। सर्वत्र जयमाप्नोति यो भक्त्या त्वां सदा स्मरेत्। गुरोः प्रसादसम्पन्नः भवसागरतारकः संसारदाहविनाशः गुरुः शान्तिप्रदायकः। इदं कवचमिष्टार्थं गुरुं ध्यायन् विचक्षणः यः पठेत् श्रद्धया युक्तः स्याद्वशी सर्वसम्पदाम्। गुरुं नमामि सततं सर्वसिद्धिप्रदायकं ज्ञानदं मोक्षदं देवं कृपालुं भक्तवत्सलं। गुरोः कृपावलम्बेन दुःखशोकविनाशनं दुर्लभं लभ्यते ज्ञानं तेन निश्चलमानसं। मन्त्रतन्त्रविदां श्रेष्ठं योगिनां परमं गुरुं भजन्ति ये सतां भावैः तेषां सिद्ध्यन्ति कामनाः। गुरोः चरणयोर्यासां भक्तिर्नित्यं दृढा सदा न तेषां विघ्नदोषाश्च न च क्लेशः कदाचन। कृपादृष्टिः सतां नित्यं गुरोः कृपा मम श्रियः। दारिद्र्यं दुःखसङ्घातं नाशयेत् गुरुभक्तितः। अज्ञानतिमिरं नाशं गुरुर्नेतुप्रकाशकं प्रेमभक्तियुतं चित्तं
कुरु मे गुरुदेव मम रक्षां कुरुष्व मे नित्यं सङ्कटनाशनं प्रभो सर्वत्र जयमाप्नोति यो भक्त्या त्वां सदा स्मरेत् गुरोः प्रसादसम्पन्नः भवसागरतारकः संसारदाहविनाशः गुरुः शान्तिप्रदायकः इदं कवचमिष्टार्थं गुरुं ध्यायन् विचक्षणः यः पठेत् श्रद्धया युक्तः स्याद्वशी सर्वसम्पदाम् गुरुं नमामि सततं सर्वसिद्धिप्रदायकं ज्ञानदं मोक्षदं देवं कृपालुं भक्तवत्सलं गुरोः कृपावलम्बेन दुःखशोकविनाशनं दुर्लभं लभ्यते ज्ञानं तेन निश्चलमानसं मन्त्रतन्त्रविदां श्रेष्ठं योगिनां परमं गुरुं भजन्ति ये सतां भावः तेषां सिद्ध्यन्ति कामनाः गुरोः चरणयोर्यासां भक्तिर्नित्यं दृढा सदा न तेषां विघ्नदोषाश्च न च क्लेशः कदाचन कृपादृष्टिः सतां नित्यं गुरोः कृपा मम श्रियः दारिद्र्यं दुःखसङ्घातं नाशयेत् गुरुभक्तितः अज्ञानतिमिरं नाशं गुरुर्नेतुप्रकाशकं प्रेमभक्तियुतं चित्तं कुरु मे गुरुदेव मम रक्षां कुरुष्व मे नित्यं सङ्कटनाशनं प्रभो सर्वत्र जयमाप्नोति यो भक्त्या त्वां सदा स्मरेत् गुरोः प्रसादसम्पन्नः भवसागरतारकः संसारदाहविनाशः गुरुः शान्तिप्रदायकः इदं कवचमिष्टार्थं गुरुं ध्यायन् विचक्षणः यः पठेत् श्रद्धया युक्तः स्याद्वशी सर्वसम्पदाम् गुरुं नमामि सततं सर्वसिद्धिप्रदायकं ज्ञानदं मोक्षदं देवं कृपालुं भक्तवत्सलं गुरोः कृपावलम्बेन दुःखशोकविनाशनं दुर्लभं लभ्यते ज्ञानं तेन निश्चलमानसं मन्त्रतन्त्रविदां श्रेष्ठं योगिनां परमं गुरुं भजन्ति ये सतां भावः तेषां सिद्ध्यन्ति कामनाः गुरोः चरणयोर्यासां भक्तिर्नित्यं दृढा सदा न तेषां विघ्नदोषाश्च न च क्लेशः कदाचन कृपादृष्टिः सतां नित्यं गुरोः कृपा मम श्रियः दारिद्र्यं दुःखसङ्घातं नाशयेत् गुरुभक्तितः अज्ञानतिमिरं नाशं गुरुर्नेतुप्रकाशकं प्रेमभक्तियुतं चित्तं कुरु मे गुरुदेव मम रक्षां कुरुष्व मे नित्यं सङ्कटनाशनं प्रभो सर्वत्र जयमाप्नोति यो भक्त्या त्वां सदा स्मरेत् गुरोः प्रसादसम्पन्नः भवसागरतारकः संसारदाहविनाशः गुरुः शान्तिप्रदायकः इदं कवचमिष्टार्थं गुरुं ध्यायन् विचक्षणः यः पठेत् श्रद्धया युक्तः स्याद्वशी सर्वसम्पदाम् गुरुं नमामि सततं सर्वसिद्धिप्रदायकं ज्ञानदं मोक्षदं देवं कृपालुं भक्तवत्सलं गुरोः कृपावलम्बेन दुःखशोकविनाशनं दुर्लभं लभ्यते ज्ञानं तेन निश्चलमानसं मन्त्रतन्त्रविदां श्रेष्ठं योगिनां परमं गुरुं भजन्ति ये सतां भावः तेषां सिद्ध्यन्ति कामनाः
गुरोः चरणयोर्यासां भक्तिर्नित्यं दृढा सदा न तेषां विघ्नदोषाश्च न च क्लेशः कदाचन कृपादृष्टिः सतां नित्यं गुरोः कृपा मम श्रियः दारिद्र्यं दुःखसङ्घातं नाशयेत् गुरुभक्तितः अज्ञानतिमिरं नाशं गुरुर्नेतुप्रकाशकं प्रेमभक्तियुतं चित्तं कुरु मे गुरुदेव मम रक्षां कुरुष्व मे नित्यं सङ्कटनाशनं प्रभो सर्वत्र जयमाप्नोति यो भक्त्या त्वां सदा स्मरेत् गुरोः प्रसादसम्पन्नः भवसागरतारकः संसारदाहविनाशः गुरुः शान्तिप्रदायकः इदं कवचमिष्टार्थं गुरुं ध्यायन् विचक्षणः यः पठेत् श्रद्धया युक्तः स्याद्वशी सर्वसम्पदाम् गुरुं नमामि सततं सर्वसिद्धिप्रदायकं ज्ञानदं मोक्षदं देवं कृपालुं भक्तवत्सलं गुरोः कृपावलम्बेन दुःखशोकविनाशनं दुर्लभं लभ्यते ज्ञानं तेन निश्चलमानसं मन्त्रतन्त्रविदां श्रेष्ठं योगिनां परमं गुरुं भजन्ति ये सतां भावः तेषां सिद्ध्यन्ति कामनाः गुरोः चरणयोर्यासां भक्तिर्नित्यं दृढा सदा न तेषां विघ्नदोषाश्च न च क्लेशः कदाचन कृपादृष्टिः सतां नित्यं गुरोः कृपा मम श्रियः दारिद्र्यं दुःखसङ्घातं नाशयेत् गुरुभक्तितः अज्ञानतिमिरं नाशं गुरुर्नेतुप्रकाशकं प्रेमभक्तियुतं चित्तं कुरु मे गुरुदेव मम रक्षां कुरुष्व मे नित्यं सङ्कटनाशनं प्रभो सर्वत्र जयमाप्नोति यो भक्त्या त्वां सदा स्मरेत् गुरोः प्रसादसम्पन्नः भवसागरतारकः संसारदाहविनाशः गुरुः शान्तिप्रदायकः इदं कवचमिष्टार्थं गुरुं ध्यायन् विचक्षणः यः पठेत् श्रद्धया युक्तः स्याद्वशी सर्वसम्पदाम् गुरुं नमामि सततं सर्वसिद्धिप्रदायकं ज्ञानदं मोक्षदं देवं कृपालुं भक्तवत्सलं गुरोः कृपावलम्बेन दुःखशोकविनाशनं दुर्लभं लभ्यते ज्ञानं तेन निश्चलमानसं मन्त्रतन्त्रविदां श्रेष्ठं योगिनां परमं गुरुं भजन्ति ये सतां भावः तेषां सिद्ध्यन्ति कामनाः गुरोः चरणयोर्यासां भक्तिर्नित्यं दृढा सदा न तेषां विघ्नदोषाश्च न च क्लेशः कदाचन कृपादृष्टिः सतां नित्यं गुरोः कृपा मम श्रियः दारिद्र्यं दुःखसङ्घातं नाशयेत् गुरुभक्तितः अज्ञानतिमिरं नाशं गुरुर्नेतुप्रकाशकं प्रेमभक्तियुतं चित्तं कुरु मे गुरुदेव मम रक्षां कुरुष्व मे नित्यं सङ्कटनाशनं प्रभो सर्वत्र जयमाप्नोति यो भक्त्या त्वां सदा स्मरेत् गुरोः प्रसादसम्पन्नः भवसागरतारकः संसारदाहविनाशः गुरुः शान्तिप्रदायकः इदं कवचमिष्टार्थं गुरुं ध्यायन् विचक्षणः यः पठेत् श्रद्धया युक्तः स्याद्वशी सर्वसम्पदाम् गुरुं नमामि सततं
सर्वसिद्धिप्रदायकं ज्ञानदं मोक्षदं देवं कृपालुं भक्तवत्सलं गुरोः कृपावलम्बेन दुःखशोकविनाशनं दुर्लभं लभ्यते ज्ञानं तेन निश्चलमानसं मन्त्रतन्त्रविदां श्रेष्ठं योगिनां परमं गुरुं भजन्ति ये सतां भावः तेषां सिद्ध्यन्ति कामनाः गुरोः चरणयोर्यासां भक्तिर्नित्यं दृढा सदा न तेषां विघ्नदोषाश्च न च क्लेशः कदाचन कृपादृष्टिः सतां नित्यं गुरोः कृपा मम श्रियः दारिद्र्यं दुःखसङ्घातं नाशयेत् गुरुभक्तितः अज्ञानतिमिरं नाशं गुरुर्नेतुप्रकाशकं प्रेमभक्तियुतं चित्तं कुरु मे गुरुदेव मम रक्षां कुरुष्व मे नित्यं सङ्कटनाशनं प्रभो सर्वत्र जयमाप्नोति यो भक्त्या त्वां सदा स्मरेत् गुरोः प्रसादसम्पन्नः भवसागरतारकः संसारदाहविनाशः गुरुः शान्तिप्रदायकः इदं कवचमिष्टार्थं गुरुं ध्यायन् विचक्षणः यः पठेत् श्रद्धया युक्तः स्याद्वशी सर्वसम्पदाम् गुरुं नमामि सततं सर्वसिद्धिप्रदायकं ज्ञानदं मोक्षदं देवं कृपालुं भक्तवत्सलं गुरोः कृपावलम्बेन दुःखशोकविनाशनं दुर्लभं लभ्यते ज्ञानं तेन निश्चलमानसं मन्त्रतन्त्रविदां श्रेष्ठं योगिनां परमं गुरुं भजन्ति ये सतां भावः तेषां सिद्ध्यन्ति कामनाः गुरोः चरणयोर्यासां भक्तिर्नित्यं दृढा सदा न तेषां विघ्नदोषाश्च न च क्लेशः कदाचन कृपादृष्टिः सतां नित्यं गुरोः कृपा मम श्रियः दारिद्र्यं दुःखसङ्घातं नाशयेत् गुरुभक्तितः अज्ञानतिमिरं नाशं गुरुर्नेतुप्रकाशकं प्रेमभक्तियुतं चित्तं कुरु मे गुरुदेव मम रक्षां कुरुष्व मे नित्यं सङ्कटनाशनं प्रभो सर्वत्र जयमाप्नोति यो भक्त्या त्वां सदा स्मरेत् गुरोः प्रसादसम्पन्नः भवसागरतारकः संसारदाहविनाशः गुरुः शान्तिप्रदायकः इदं कवचमिष्टार्थं गुरुं ध्यायन् विचक्षणः यः पठेत् श्रद्धया युक्तः स्याद्वशी सर्वसम्पदाम् गुरुं नमामि सततं सर्वसिद्धिप्रदायकं ज्ञानदं मोक्षदं देवं कृपालुं भक्तवत्सलं गुरोः कृपावलम्बेन दुःखशोकविनाशनं दुर्लभं लभ्यते ज्ञानं तेन निश्चलमानसं मन्त्रतन्त्रविदां श्रेष्ठं योगिनां परमं गुरुं भजन्ति ये सतां भावः तेषां सिद्ध्यन्ति कामनाः गुरोः चरणयोर्यासां भक्तिर्नित्यं दृढा सदा न तेषां विघ्नदोषाश्च न च क्लेशः कदाचन कृपादृष्टिः सतां नित्यं गुरोः कृपा मम श्रियः दारिद्र्यं दुःखसङ्घातं नाशयेत् गुरुभक्तितः अज्ञानतिमिरं नाशं गुरुर्नेतुप्रकाशकं प्रेमभक्तियुतं चित्तं कुरु मे गुरुदेव मम रक्षां कुरुष्व मे नित्यं सङ्कटनाशनं प्रभो
सर्वत्र जयमाप्नोति। यो भक्त्या त्वां सदा स्मरेत् गुरोः प्रसादसम्पन्नः भवसागरतारकः संसारदाहविनाशः गुरुः शान्तिप्रदायकः। इदं कवचमिष्टार्थं गुरुं ध्यायन् विचक्षणः यः पठेत् श्रद्धया युक्तः स्याद्वशी सर्वसम्पदाम्।